सौदर्श न्युजिहाना दिशि विदिशि तिरस्कृत्य सावित्रमर्चिः बाह्याबाह्यान्धकार क्षतजगदगदङ्कारभूम्ना स्वधाम्ना धोखर्जूदूरगर्ज द्विपुधरिपुवधूकण्ठवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां भीप्सितानि यस्य स्मरणमात्रेण विद्रवन्ति सुरारयः सहस्रारणमस्तुभ्यम् विष्णुपानितलाश्रय शृणुष्वेहदिजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टादृष्टार्धसाधकं शिरः सुदर्शनः पातु ललाटं चक् नायकः घ्राणं पातु महादैत्य रिपुरव्यादृसौ मम सहस्रारश्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रम् जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजौ मे पातु विजयी करौ कैटभनासनः षट्कोनः संस्थितः पातु हृदयं धाममामकं मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलं सर्वायुधमयः पातु कठिं श्रोणीं महाद्युतिः सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायः जानुनी तु जगत्पतिः जङ्घे पातु ममाजस्रम् अहिर्बुद्ध्यः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्धसिद्धिर्विपुला, करस्था भवति ध्रुवं कूष्माण्डाचण्डभूताद्याः ये च दुष्टाः ग्रहस्मृताः पालयन्ते वर्मणोऽस्य प्रभावतः कुष्ठापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्त्येतन्मन्त्रिताम्बु पानात्सप्तदिनावधि अनेन मन्त्रितामृत्स्नाम् तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा त्रिजगन्नरः वर्मणोऽस्य प्रभावेन सर्वान् कामानवाप्नुयात् श्रीसुदर्शनकवचं सम्पूर्णम् सौदर्शण्युज्जिहाना दिशि विदिशि तिरस्कृत्य सावित्रमर्चिः बाह्याबाह्यान्धकार क्षतजगदगदङ्कारभूम्ना स्वधाम्ना धोखर्जूदूरगर्ज द्विपुधरिपुवधूकण्टवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां वीप्सया भीप्सितानि यस्य स्मरणमात्रेण विद्रवन्ति सुरारयः सहस्रारणमस्तुभ्यम् विष्णुपानितलाश्रय शृणुष्वेहदिजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टादृष्टार्धसाधकं शिरः सुदर्शनः पातु ललाटं च नायकः घ्राणं पातु महादैत्य रिपुरव्यादृसौ मम सहस्रारश्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रम् जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजौ मे पातु विजयी करौ कैटभनासनः षट्कोनः संस्थितः पातु हृदयं धाममामकं मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम् सर्वायुधमयः पातु कठिं श्रोणीं महाद्युतिः सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायः जानुनी तु जगत्पतिः जङ्घे पातु ममाजस्रम् अहिर्बुद्ध्यः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्धसिद्धिर्विपुला, करस्था भवति ध्रुवं कूष्माण्डाचण्डभूताद्याः ये च दुष्टाः ग्रहस्मृताः पालयन्ते निसम्भीताः वर्मणोऽस्य प्रभावतः कुष्ठापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्त्येतन्मन्त्रिताम्बु पानात्सप्तदिनावधि अनेन मन्त्रितामृत्स्नाम् तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः वर्मणोऽस्य प्रभावेन सर्वान् कामानवाप्नुयात् श्रीसुदर्शनकवचं सम्पूर्णम् सौदर्शण्युज्जिहाना दिशि विदिशि तिरस्कृत्य सावित्रमर्चिः बाह्याबाह्यान्धकार क्षतजगदगदङ्कारभूम्ना स्वधाम्ना धोखर्जूदूरगर्ज द्विपुधरिपुवधूकण्टवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां वीप्सया भीप्सितानि यस्य स्मरणमात्रेण विद्रवन्ति सुरारयः सहस्रारणमस्तुभ्यम् विष्णुपानितलाश्रय शृणुष्वेहदिजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टादृष्टार्धसाधकं शिरः सुदर्शनः पातु ललाटं च नायकः घ्राणं पातु महादैत्य रिपुरव्यादृसौ मम सहस्रारश्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रम् जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजौ मे पातु विजयी करौ कैटभनाशनः षट्कोनः संस्थितः पातु हृदयं धाममामकं मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलं सर्वायुधमयः पातु कठिं श्रोणीं महाद्युतिः सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायः जानुनी तु जगत्पतिः जङ्घे पातु ममाजस्त्रम् अहिर्बुद्ध्यः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्धसिद्धिर्विपुला, करस्था भवति ध्रुवम् कूष्माण्डाचण्डभूताद्याः ये च दुष्टाः ग्रहस्मृताः पालयन्ते निसम्भीताः वर्मणोऽस्य प्रभावतः कुष्टापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्त्येतन्मन्त्रिताम्बु पानात्सप्तदिनावधि अनेन मन्त्रितामृत्स्नाम् तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा त्रिजगन्नरः वर्मणोऽस्य प्रभावेन सर्वान् कामानवाप्नुयात् श्रीसुदर्शनकवचं सम्पूर्णम्